मित्राणि अद्यतन वीडियो नाम अहम् आगतवान् अक्षरम् अत्र अक्षरे एकः प्रकोष्ठः अस्ति। प्रकोष्ठे कश्चन लेखकः अस्ति, श्रीमान् वेङ्कटेशमहोदयः इदानीं लेखनम् आरब्धवान् अस्ति। माननीयस्य शेषाद्रिमहोदयस्य विषये किञ्चित् लेखनं चलत् अस्ति। तस्य सः एकं निर्मितवान् लेखनपीठं निर्मितवान्। भवन्तः पश्यन्तः सन्ति, पश्यतु, तेनैव निर्मितं नाम अक्षरे विद्यमान सामान्यवस्तूनि गृहीत्वा उपरि गत्वा सामान्यवस्तूनि पैप् इति कथ्यमानं तादृशवस्तूनि योजयित्वा ततः एव अत्र इतोपि आश्चर्यं नाम अत्र पश्यन्तु, अत्र पृष्ठतः भवन्तः पश्यन्तः सन्ति एकः शरावः, कूप्याः शरावं योजयित्वा सः एतादृशमेकं निर्मितवान्। स्वयम् एतादृशं निर्मितवान्। निवृत्तेः अनन्तरं जीवने एवं प्रवृत्तिः भवति चेत् समयः सुष्ठुतया गच्छति इति अद्यतन वीडियो अहं दर्शयितुम् इष्टवान्।